मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। अद्य द्वितीयः पाठः। इतः प्रागस्माभिः भूमिकारूपेण कारकप्रकरणम् अधिकृत्य किञ्चित् प्रोक्तमासीत्। इदानीं ततः अग्रे वक्तुम् अहम् आरभे। गतदिने कारकप्रकरणस्य औचित्यं पुनः प्रथमा विभक्त्यर्थविधायके द्वे सूत्रे वर्तेते। अत्र प्रकरणे प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्येकं सूत्रं, संबोधने चैति द्वितीयं सूत्रम्। तत्र प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इत्यस्य व्याख्यानम् अस्माभिः आरब्धम्। तत्र सूत्रार्थावबोधाय किं किम् अस्माभिः अवश्यं ज्ञेयम् इति प्रतिपादनीयम् इदानीं वर्तते। पाठस्य आरम्भेऽपि अस्माभिः प्रोक्तं सर्वादौ सूत्रे कति पदानि सन्ति, किं पदं प्रथमान्तं द्वितीयान्तं वा पदपरिचयः आवश्यकः, अनन्तरं किं समस्तं पदं किं वा व्यस्तं पदम् इत्यस्यापि ज्ञानम् अपेक्षितं भवति छात्राणाम्। पुनः कस्य सूत्रस्य अधिकारः, केषां केषां पदानाम् अनुवृत्तिः, पुनः कथं वाक्ययोजना, परिभाषाणां कथं संचारः इत्यादयः विषयाः सूत्रार्थावबोधाय छात्रैः अवश्यं ज्ञेयाः भवन्ति। सर्वेषां विषयाणां साधनानां सर्वत्र उपयोगः इति नास्ति, किन्तु पदानां परिचयः, समासस्य ज्ञानं, पदार्थावबोधः तु सर्वत्र आवश्यकं भवति। यतः सर्वमपि सूत्रम् अन्ततः वाक्यात्मकं भवति। सूत्रार्थबोधः वाक्यार्थबोधः, वाक्यार्थज्ञानं प्रति पदार्थज्ञानं कारणम् इति सर्वेषां विदितचरम्। अतः पदार्थज्ञानाय एतावत् सर्वम् अस्माभिः करणीयं भवति। भवद्भिः सर्वैः ज्ञायतेव। तस्मिन् दिने यः विषयः आरब्धः स विषयः इदानीम् उच्यते। प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इति सप्तम्यन्तं पदं, प्रथमेति प्रथमान्तं पदं, प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे इत्यत्र कथं समासः, कस्य विग्रहः इत्यादिकं प्रतिपादनीयम् इदानीं वर्तते। तस्मिन् दिने किञ्चित् उक्तमासीत्, यथा पदं पदं प्रति इति प्रतिपदम् अत्र अव्ययीभाव समासः इति सर्वैर्ज्ञायतेव। प्रतिपदम् अर्हति इत्यर्थे प्रतिपद अम् इति द्वितीयान्तात् सुबन्तात् तदर्हति इति सूत्रेण अर्हति इत्यर्थे ठञ् प्रत्यये कृते सति प्रातिपदिकम् इति रूपं सिद्ध्यति। प्रातिपदिक शब्दस्य पाणिनिदिशा रूढ़िः ज्ञायतेव। अतएव भगवता पाणिनिना प्रातिपदिक शब्दस्य शक्त्यवबोधाय सूत्रद्वयं रचितं। तच्च सूत्रद्वयम् अस्माभिः अजन्त पुल्लिंग प्रकरणस्य आदौ अधीतमेव। अथापि प्रातिपदिक शब्दः योगरूढ़ः। यथा कथंचित् प्रातिपदिक शब्दस्य व्युत्पत्तिः अस्माभिः कर्तुं शक्यते इति कृत्वा परंपरायां प्रातिपदिक शब्दस्य तथा विधा व्युत्पत्तिः सर्वत्र प्रदर्शिता वर्तते। अतः
पदम पदम प्रति इति प्रतिपदम, प्रतिपदम अर्हति इति प्रातिपदिकम्। प्रातिपदिक शब्दस्य कथं नपुंसकत्वम् इदमपि अस्माभिः तस्मिन् दिने चर्चितम्। एकः विषयः यतः अत्र सर्वेपि विद्वांसः सम्बद्धाः सन्ति, अतः विग्रह संदर्भे तस्मिन् दिनेपि अस्माभिः किञ्चित् उक्तमासीत्। परम्परायाम् इति वक्तुं न शक्यते, किन्तु छात्राः सौकर्याय पदम पदम इति इत्यपि विग्रहं वदन्ति। किन्तु ईदृशे विषये अस्माभिः अन्वेषणं यत् कृतं, यद्यपि पदम पदम इति द्विर्वचनेन विप्सा उक्ता, अथापि द्विर्वचनेन उक्तायां विप्सायामपि तस्यामेव विप्सायां द्योतकतया प्रतिशब्दस्य प्रयोगः अवश्यं करणीयः। यतः स्वरूपाणाम् एक शेष एक विभक्तौ इति सूत्रे प्रत्यर्थम् इत्यस्य विग्रह प्रदर्शन काले भगवता पतंजलिना अर्थम अर्थम प्रतीति प्रत्यर्थम, अर्थान अर्थान प्रतीति प्रत्यर्थम एवं रूपेण तत्र विग्रह प्रदर्शितः वर्तते। एतावता उक्तार्थानाम् अप्रयोगः इति न्यायं प्रबाध्य प्रकृते द्विर्बद्धं सुबद्धं भवति, यथा द्वौ ब्राह्मणौ द्वौ अपूपौ इत्यादिरीत्या द्विर्वचनेन विप्सायाम् उक्तायाम् अपि प्रतिशब्दस्य प्रयोगः अत्र क्रियते। अत्र एकः विषयः कदाचित् एकेन पंडितेन प्रोक्तमासीत्, भो उक्तार्थानाम् अप्रयोगः इति न्यायः वाचक विषये प्रवर्तते न तु द्योतक विषये। प्रकृते प्रतिशब्दः द्योतकः, द्विर्वचनमपि द्योतकम्, एतावता अत्र न्यायस्य विषयता नास्तीति तन्न अग्रे शेखरे अनभितिति सूत्र व्याख्यानावसरे स्वयमेव स्पष्टी भविष्यति। यथा उक्तार्थानाम् अप्रयोगः इति न्यायः वाचक विषये प्रवर्तते, तथैव द्योतक विषयेपि प्रवर्तते। अतएव भगवता पतंजलिना अध्यागच्छति, पर्यागच्छति इत्यादिषु स्थलेषु आगच्छति इत्यनेनैव अर्थस्य लाभात् पुनः उक्तार्थानाम् अप्रयोगः इति न्यायेन अधि इत्यस्य प्रयोगः न स्यात्, परिशब्दस्य प्रयोगः न स्यात् इति आशंकां विधाय द्वौ अपूपौ इति दृष्टान्तेन समाधानं दत्तं वर्तते। विषयश्च प्रोक्तः शेखरकृता शेखरे। एतावता यथा वाचक विषये अयं न्यायः प्रवर्तते, तथैव द्योतक विषयेपि प्रवर्तते। अतः प्रतिशब्दस्य द्योतकत्वात् नायं न्याय विषयः इति वक्तुं न शक्यते, अपितु स्वरूपाणाम् एक शेष एक विभक्तौ इत्यादि सूत्रस्थ भाष्य प्रामाण्येन यद्यपि पदम पदमिति कथनेनैव विप्सा लब्धा, अथापि तामेव विप्सां वक्तुं प्रतिशब्दस्य विग्रहे अवश्यं प्रयोगः कार्यः तथैव आचार्याणाम् अभिमतिः प्रतीयते। पुनः एकः विषयः यद्यपि अन्यासु टीकासु क्वापि नैव चर्चितः, किन्तु लक्ष्मी टीकाकृतभिः सभापति शर्मोपाध्याय वर्यैः लक्ष्मी टीकायाम् अयं विषयः प्रतिपादितः वर्तते। संक्षेपेण किञ्चित् वदामि, यतोहि अत्र सर्वेपि विद्वांसः सन्ति, छात्राः अपि सन्ति, अथापि सर्वेषां बोधाय अवश्यं भवेत् इति कृत्वा। तत्र प्रातिपदिक शब्दस्य कुत्र शक्तिः इत्यत्र अस्माकं संशयः नास्ति।
यथा व्याकरणे वृद्धिपदेन किं ग्राह्यं वृद्धिपदस्य कः अर्थः इत्यत्र संशयो न भवति वृद्धिरादैचिति सूत्रस्य सत्वात्। तथैव प्रातिपदिक शब्दस्य कुत्र शक्तिः इत्यत्रापि संशयः न भवति यतो हि शक्तिग्राहकं सूत्रद्वयं भगवता स्वयमेव कृतं वर्तते। किन्तु अत्र लक्ष्मी टीका कृता प्रातिपदिक शब्द व्युत्पत्त्यापि स एव अर्थः कथं लभ्यते एतदर्थं यत्नः कृतः वर्तते। तत्र सरणिः रीतिः या वर्तते तां रीतिम् अहं वदामि। प्रतिपदम् अर्हति इत्यत्र अर्हति इत्यर्थे द्वितीयान्तात् ठञ् प्रत्ययः यतो हि तदिति द्वितीयान्तम् अतः द्वितीयान्तात् सुबन्तात् अर्हति अर्थे ठञ् प्रत्ययः भवति। किन्तु तत्र चिन्ता भवति अर्हति इति तिङन्तस्य प्रयोगे द्वितीया नैव प्राप्यते। अर्ह धातुः योग्य भवनार्थकः तस्य अकर्मकत्वात् कर्मणः अभावात् अत्र कथं द्वितीया। यदा द्वितीया नास्ति तदा द्वितीयान्तात् समर्थात् प्रातिपदिकात् ठञ् प्रत्ययस्य कथं साधुत्वम् इति चिन्ता स्वयमेव कौमुद्यां कृता वर्तते। चिन्तां विधाय आचार्याः प्रोक्तवन्तः अत्र लब्धुम् इत्यस्य अध्यारः एवञ्च तत्र लभ धातुः सकर्मकः एतावता कर्म संभवति कर्मणि द्वितीयापि संभवति अतः द्वितीयान्तात् प्रातिपदिकात् अर्हति अर्थे ठञ् प्रत्ययः वक्तुं शक्यते। एवञ्च किम् आगतं प्रतिपदम् अर्हति एतावन् मात्रं विग्रहवाक्यं न भवति अपितु प्रतिपदं लब्धुम् अर्हति ईदृशं विग्रहवाक्यम्। एवञ्च अत्र लाभक्रियायाः कर्मत्वं प्रतिपद पदार्थे अस्माभिः प्राप्तम्। एवञ्च तत्र द्वितीया भवति। कुतः लब्धुम् इत्यत्र तुमुन् प्रत्ययः यद्यपि कृत् प्रत्ययः किन्तु अव्ययसंज्ञा प्रयोजकः तद्योगे षष्ठी न भवति। अर्हतीति तु तिङन्तम् अतः तत्र षष्ठ्या अवसरः नास्ति। अतः प्रतिपदम् इत्यत्र द्वितीया द्वितीयान्तञ्च प्रातिपदिकमिति कृत्वा अर्हति इत्यर्थे तत्र ठञ् प्रत्ययः भवेन्नाम। प्रक्रिया तु एवं वक्तुं शक्यते प्रतिपदं लब्धुम् अर्हति किन्तु अर्थस्य कथं संगतिः। यथा पंकज शब्दः योगरूढः तदवत् प्रकृते प्रातिपदिक शब्दोपि टीकाकाररीत्या योगरूढः न तु वृद्धि शब्दवत् केवलं रूढः अयमेव अत्र अभिप्रायः। तर्हि पंकज शब्दस्य या व्युत्पत्तिः अस्माभिः प्रदर्श्यते तत्र या प्रकृतिः यस्तावत् प्रत्ययः प्रकृतिप्रत्ययोः अर्थः तत्र संघटते कमलरूपे अर्थे। प्रकृतेपि तथा भाव्यम्। प्रातिपदिक शब्दस्य यस्तावत् वाच्यार्थः धातु भिन्नं प्रत्यय भिन्नं प्रत्यांत तदादि भिन्नं अर्थवत् शब्दस्वरूपम् तस्मिन् शब्दस्वरूपे प्रातिपदिक शब्दस्य या व्युत्पत्तिः सा व्युत्पत्तिः घटते न वा इति अवश्यम् अत्र विचारणीयम्। एवमेव कृदन्त शब्दे तद्धितान्त शब्दे समास शब्दे येषु चतुर्षु प्रातिपदिक शब्दस्य व्युत्पत्तिः अत्र संघटनीया। यथा पंकज शब्दस्य व्युत्पत्तिः कमल रूपे अर्थे घटते
यथा पंके जायते अर्थात पंकाधिकरणक जनीकर्तृत्वं कमले वर्तते अवयवार्थ घटते तथैव प्रातिपदिक शब्दस्य या व्युत्पत्तिः सा व्युत्पत्तिः अत्र चतुर्षु नाम प्रातिपदिकस्य यद् उद्देश्यं तेषु चतुर्षु शब्दस्वरूपेषु नैव घटते सामान्यतः। यतः इदानीं प्रतिपदं लब्धुम् अर्हति यथा अस्माभिः उक्तमासीत् प्रति छात्रं पुस्तकं देहि। तर्हि प्रति छात्रम् इत्यस्य कः अर्थः? सकलः छात्रः संपूर्णः छात्रः। तदा किं फलति? सर्वेभ्यः छात्रेभ्यः पुस्तकं देहि। प्रकृतेपि प्रतिपदं लब्धुम् अर्हति इयं व्युत्पत्तिः। प्रतिपदम् अत्र विप्सा, विप्सा तावत् व्याप्तिः, व्याप्तिस्तावत् साकल्येन सम्बन्धः, सर्वैः साकं सम्बन्धः सामान्य भाषायाम्। एवञ्च प्रतिपदं सकलानि संपूर्णानि यानि पदानि तानि पदानि लब्धुं यत् अर्हति तत् प्रातिपदिकं भवति। पश्यतु अत्र प्रातिपदिकं किमस्ति? राजन् ङस् पुरुष सु इति समुदायः अथवा राम इति शब्दः। अयं राम शब्दः सर्वाणि पदानि लब्धुम् अर्हति किम्? पुनश्च अर्थस्य अस्पष्टतापि नास्ति। लब्धुम् अर्हति केन रूपेण, कथम वा लब्धुम् अर्हति? यतो हि पदं तावत् द्विविधं व्याकरणे प्रसिद्धं तद्भवद्भिः ज्ञातचरम्। यद्यपि अन्यानि पदानि अपि सन्ति। भगवता पाणिनिना यथा सुप्तिगन्तं पदं स्वादिषु अश्रवनाम स्थाने सीति च नः के इत्यादीनि अन्यानि सूत्राणि अपि तैर्रचितानि, भगवता रचितानि। किन्तु प्रसिद्धिस्तावत् द्वयोः। कयोः? सुबन्त तिगन्तयोः। एवञ्च अर्थः भवति प्रतिपदं सकलं पदं सर्वं तिगन्तं सुबन्तं च लब्धुम् अर्हति यत्तत् प्रातिपदिकम्। केन रूपेण लब्धुम् अर्हति इति जिज्ञासा भवति। यतो हि अर्थस्य स्पष्टता नास्ति अत्र। प्रातिपदिकं रामादि प्रातिपदिकं रामः इति सुबन्तं गच्छति पठति इति तिगन्तं वा कथं लब्धुम् अर्हति, केन प्रकारेण लब्धुम् अर्हति इति जिज्ञासा भवति। तत्र तावद् व्याख्यानं नास्ति। लक्ष्मी टीका कृता एकं पदम् अन्यद् तत्र योजितम् उद्देश्यतया उद्देश्य विधया आहत्य इदानीं विवरणं किं भवति? प्रतिपदम् उद्देश्यतया उद्देश्य विधया लब्धुम् अर्हति यत् तत् प्रातिपदिकम्। किन्तु इयं व्युत्पत्तिः प्रातिपदिके नैव घटते। कुतः? पश्यतु का स्थितिर्भवति। पदं रामः इति सुबन्तम्। इदं सुबन्तं पदं कस्यापि प्रातिपदिकस्य उद्देश्यं न भवति। अपितु पूर्वं प्रातिपदिकम् अनन्तरं स्वादि प्रत्ययः तदनन्तरं सुप्तिगन्तं पदमिति सूत्रेण पदसंज्ञा भवति। अतः प्रातिपदिकं पूर्वम् अनन्तरं पदं भवति। अतः प्रातिपदिकस्य कथमपि उद्देश्यं पदम् अर्थात् सुबन्तं तिगन्तं वा भवितुं नार्हति। एतावता प्रतिपदम् इत्यत्र अर्थात् प्रतिपद शब्द घटकस्य पद शब्दस्य सुबन्तं तिगन्तम् इत्यर्थः प्रतिपाद्यते। तदा इयं व्युत्पत्तिः प्रातिपदिके नैव घटते। एतावता पद शब्दस्य व्याकरणशास्त्रे प्रसिद्धम् अर्थं विहाय
लक्ष्मी टीका कृता अत्र पदशब्देन पारिभाषिकं पदं गृहीतं वर्तते। तच्च पदं कीदृशम् इति जिज्ञासायां तत्र प्रोक्तं तैः अत्र पदपदञ्च प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदक धर्मवत् परम्। अस्य अयम् अभिप्रायः वर्तते। सरल भाषया उच्यते चेत् अत्र प्रतिपद शब्द घटकः यः पद शब्दः स पद शब्दः सुबन्तं तिगन्तं नैव ब्रूते अपितु अर्थवद धातुर प्रत्ययः प्रातिपदिकं कृत्तद्धित समासाश्च इति सूत्रद्वये यद उद्देश्य भूतं शब्दस्वरूपं तदेव अत्र पद शब्देन ग्राह्यम्। तदेव इदानीं परिष्कार रूपेण वक्ति। पश्यतु, अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रं संज्ञासूत्रम्। संज्ञासूत्रमस्ति इति कृत्वा अत्र विधिसूत्रत्वं नास्ति न। संज्ञासूत्रेपि किंचित् उद्देश्यं भवति, किंचित् विधेयञ्च भवति। किं विधेयं किंच उद्देश्यम् इति विचारयामश्चेत् प्रकृते अर्थवद धातुर प्रत्ययः प्रातिपदिकम् इति सूत्रेण प्रातिपदिक संज्ञा विधेया। उद्देश्यं तावत् वर्तते धातु भिन्नं प्रत्यय भिन्नं प्रत्यांत तदादि भिन्नं अर्थवत् शब्द स्वरूपम् इति उद्देश्यम्। एवमेव कृतद्धित समासाश्च इति सूत्रं वर्तते, प्रातिपदिक संज्ञा विधायकं सूत्रम्। अनेन सूत्रेण प्रातिपदिक संज्ञा विधेया। अत्र विधेयं तावत् प्रातिपदिक संज्ञा। उद्देश्यं किं तदा उच्यते कृदन्त शब्दः तद्धितान्त शब्दः समासस्य। प्रकृते विधेयं यदा प्रातिपदिक संज्ञा विधेयभूता वर्तते अतः विधेयता प्रातिपदिक संज्ञायाम्। उद्देश्यं किमस्ति शब्दस्वरूपम्, अर्थात् धातु भिन्नं प्रत्यय भिन्नं प्रत्यांत तदादि भिन्नं शब्दस्वरूपम् उद्देश्यम्। एवमेव कृदंत शब्दः तद्धितान्त शब्दः समास शब्दः तत्र उद्देश्यभूतः। उद्देश्यता येषु चतुर्षु वर्तते। उद्देश्यं यदा कृदंत शब्दः कृदन्तः तद्धितान्तः समासः उद्देश्यतावच्छेदकं तन्निष्ठः धर्मः, अर्थात् प्रकृते उद्देश्यतावच्छेदकः धर्मः भवति। अत्र धातु भिन्न प्रत्यय भिन्न प्रत्यांत तदादि भिन्नार्थवत् शब्द स्वरूपत्वं कृदंत तदादित्वं तद्धितान्त तदादित्वं समासत्वञ्च इमे चत्वारः धर्माः प्रकृते उद्देश्यतावच्छेदकाः। एवञ्च एवं संघटनमस्ति प्रातिपदिक संज्ञानिष्ठा या विधेयता तादृश विधेयता निरूपिता उद्देश्यता क्व क्व वर्तते धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्ने अर्थवती शब्द स्वरूपे कृदंत तदादौ तद्धितान्त तदादौ समासे च उद्देश्यतावच्छेदकाः धर्माः इदानीं भवन्ति। धातु भिन्न प्रत्यय भिन्न प्रत्यांतदादि भिन्नार्थवत् शब्द स्वरूपत्वं कृदंत तदादित्वं तद्धितान्त तदादित्वं समासत्वञ्च एवञ्च प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदकाः ये चत्वारः धर्माः तदवन्तः शब्दाः अत्र पद शब्देन ग्राह्या भवन्ति। एवञ्च प्रतिपदं लब्धुम् अर्हति अत्र विग्रहस्य अभिप्रायः भवति। इदानीं
प्रतिपदम संपूर्णम पदम सकलम पदम अर्थात धातु भिन्न प्रत्यय भिन्न प्रत्यांत तदादि भिन्नम अर्थवत् शब्द स्वरूपम एकम कृदंत तदादि इति द्वितीयम तद्धितांत तदादि इति तृतीयम समासः इति चतुर्थम एवं भूतानि यानि पदानि तानि पदानि उद्देश्यतया लब्धुम अर्हति यत्तत् प्रातिपदिकम् अयमेव व्युत्पत्तेर अभिप्रायः एवंच इयं व्युत्पत्तिः सर्वत्र रामादौ प्रातिपदिके घटते इति कृत्वा व्युत्पत्तेर अयम अभिप्रायः तत्र लक्ष्मी टीका कृता वर्तते अयमेव अभिप्रायः तत्र वर्णितः किन्तु अत्र अन्येपि केचन विषयाः भवितुमर्हन्ति कथम उद्देश्यतया इदमेव पदम अध्याहृतं लक्ष्मी टीका कृता तत्र विधेयतया निमित्ततया इदमपि पदम तेन वक्तुं शक्येत किन्तु निमित्ततया विधेयतया इत्यादिकं पदं विहाय उद्देश्यतया इति पदम अध्याहृतं तत्र अभिप्रायः वर्तते यदि विधेयतया इति उच्यते अथापि अर्थस्य संगतिर्न भवति यतो हि प्रातिपदिकस्य पदं तावत् विधेयं न भवति प्रातिपदिकम् उद्दिश्य तत्र अथवा तत्र विधेय रूपेण किमपि प्रातिपदिकं सुबन्तं तिगन्तं पदं न प्राप्नोति अथवा सुबन्तस्य तिगन्तस्य वा निमित्तं प्रातिपदिकं प्रातिपदिकस्य निमित्तं सुबन्तं तिगन्तं वा न भवति एतावता निमित्तत्वेन विधेयत्वेन इति अनुक्त्वा टीका कृता उद्देश्यतया इति पदं प्रयुक्तं वर्तते एवंच इदं वक्तुं शक्यते अन्ते तत्र सरल संस्कृतेन सामान्य भाषया परिष्कारं विहाय इदं वक्तुं शक्यते प्रतिपदम् इत्यत्र पदशब्देन सुबन्तं तिगन्तं नैव ग्राह्यम् अपितु अत्र पदशब्देन पारिभाषिकं पदं ग्राह्यं तच्च पारिभाषिकं पदं किं तत्र टीकाकार शब्दे प्रातिपदिक संज्ञानिष्ठ विधेयता निरूपित उद्देश्यतावच्छेदक धर्मवन्तः शब्दाः अत्र गृह्यन्ते अर्थात् ते च शब्दाः धातुभिन्न प्रत्ययभिन्न प्रत्यांतदादिभिन्नार्थवत् शब्दस्वरूपाः कृदन्त शब्दाः तद्धितान्त शब्दाः समास शब्दाः इमे चतुर्विधाः शब्दाः अत्र विग्रहे पदशब्देन ग्राह्या अइमे चत्वारः चतुर्विधाः शब्दाः प्रातिपदिकस्य उद्देश्यभूताः एतावता इयं व्युत्पत्तिः अत्र घटते अतः प्रातिपदिक शब्दः वृद्ध्यादि शब्दवत् न केवलं रूढः अपितु योगरूढः इति भाति अत्र अन्येपि बहवः प्रकाराः तत्र तत्र प्रदर्शिताः सन्ति अथवा एवमपि वक्तुं शक्यते प्रतिपदम् इत्यत्र पदशब्देन नैयायिकाभिमतं सक्तं पदं ग्राह्यम् एवंच सर्वाणि सक्तानि शब्दस्वरूपाणि यत् उद्देश्यतया लब्धुम अर्हति तत् प्रातिपदिकम् किन्तु अत्रापि तदेव दूषणम् तत्र सक्तं पदमिति उच्यते चेत् धातुरपि आगच्छति प्रत्ययः अपि अत्र आगच्छति प्रत्ययं धातुञ्च उद्देश्यतया प्रातिपदिकं नैव लभते एतावता अत्रापि संकोचः करणीयः भवति अधातु इत्यादि पर्युदास बलेन
सक्तं पदमपि अत्र धात्वादि अतिरिक्तमेव ग्राह्यम् इति वक्तव्यं भवति। किन्तु एवं रीत्या सभापति शर्मोपाध्यायेन प्रातिपदिक शब्दस्य व्युत्पत्तिः कथं संघटते, कथं प्रातिपदिके प्रदर्शनीया इत्यादि एका रीतिः तत्र प्रोक्ता वर्तते। अस्तु, इदानीम् अन्ते सामान्य छात्राणां कृते पदं पदं प्रति प्रतिपदम् इति अव्ययीभावः, प्रतिपदम् उद्देश्यतया लब्धुम् अर्हति इति विग्रहं प्रदर्श्य, प्रतिपदम् इति द्वितीयान्तात् समर्थात् सुबन्तात् तदर्हति इति सूत्रेण ठञ् प्रत्ययः प्रातिपदिक शब्दः साधुतां याति। प्रातिपदिक शब्दः वृद्ध्यादि शब्दवत् नैव केवलं रूढः अपितु योगरूढः पंकजादि शब्दवद् इति ज्ञेयम्। अनन्तरं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः। अयं समासः सुकरः। प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति षष्ठी तत्पुरुषः। अत्र यद्यपि प्रातिपदिकस्य अर्थः इति विग्रहः न्यायादिषु ग्रन्थेषु भिन्नरीत्या अवाप्यते, तस्य अर्थस्य प्रसिद्धिरपि लोके अस्माभिः अवगम्यते। किन्तु प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति षष्ठी समासं प्रदर्श्य टीकाकृता अत्र भिन्नमेव वर्णनं कृतं वर्तते। सामान्यतः अस्माभिः कोशे ज्ञायते अर्थः अभिधेयः। यथा भवद्भिः सर्वैः तर्कसंग्रह ग्रन्थस्य दीपिका टीका, न्यायबोधिनी टीका, अन्या बहव्यः टीका अधीता स्युः। तत्र पदार्थ शब्दस्य यथा विवेचनं सरलरीत्या टीकाकृद्भिः कृतं वर्तते, तद्वदत्र व्याख्यानं कर्तुं शक्यते। किन्तु तद्व्याख्यानं विहाय लक्ष्मी टीका कृता अन्यदेकं व्याख्यानं प्रस्तुतं। तच्च व्याख्यानं कथम् एकवारम् अहं वदामि। अत्र अर्थ उपयाच्यायाम् एकस्तावत् धातुः चुरादी प्रकरणे पठ्यते। अर्थ धातोः याचना अर्थः इति अत्यन्तं प्रसिद्ध्यति, भवद्भिः सर्वैः ज्ञायते एव। किन्तु एकः अन्यः अपि विषयः कौमुद्याः मंगलाचरण पाठन काले सर्वैः श्रूयते ज्ञायते। धातवः अनेकार्थकाः। कौमुद्यां यस्य धातोः यः अर्थः प्रदर्शितः स एव सर्वत्र अर्थः इति न। धातवः अनेकार्थकाः, केचन प्रसिद्धाः केचन अप्रसिद्धाः। तत्र अत्यन्तं प्रसिद्धाः अर्थाः तत्र दत्ताः सन्ति, किन्तु ते अर्थाः उपलक्षणभूताः अन्येषाम् अर्थानाम्। एवञ्च याचनार्थकः जः अर्थधातु सः ज्ञानार्थकः अत्र इति टीकाकृता अंगीकृतम्। एवञ्च अर्थधातोः ज्ञानम् अर्थः। यद्यपि वैयाकरणरीत्या सर्वत्र ज्ञानानुकूलः इत्थमेव प्रतिपाद्यते, किन्तु परिष्कार काले सर्वत्र तथा त्यागः क्रियते। न्याय रीतिम् आदाय प्रायेण व्याख्यानं क्रियते। एकम् उदाहरणं, यद्यपि अत्र प्रसङ्गः नास्ति, अन्यथा कस्यचित् क्लेशः स्यात्। कथम् एवम् उच्यते अस्माभिः, यथा कर्तुरीप्सित तमं कर्म इति सूत्रस्य व्याख्यानावसरे तत्र इप्सित शब्दस्य व्याख्याने पश्यतु। तत्र इप्स धातोः सम्बन्धेच्छा। यद्यपि यत्र इच्छार्थकः धातुः तत्र इच्छानुकूलः व्यापारः, इच्छानुकूलः व्यापारः सर्वत्र उच्यते, किन्तु
यदा परिष्कारस्य सरणिः परिष्कारस्य रीतिः तत्र तत्र ज्ञानमात्रम् इच्छामात्रम् एवमपि अर्थम् अङ्गीकृत्य व्याख्यानं कृतं वर्तते। अतएव अत्र टीकाकृता किं कृतम्, अर्थधातोः ज्ञानमात्रमर्थः, अयं धातुः सकर्मकः, अतः अर्थ्यते बुध्यते ज्ञायते यः सः अर्थः, अर्थात कर्म साधनः अयं शब्दः। कर्म साधनः प्रायेण साधन शब्दस्य कारके प्रसिद्धिः, किन्तु यत्र तत्र अयं शब्दः भवद्भिः अवश्यं प्राप्यते। करण साधनः, कर्म साधनः, भाव साधनः, तत्र साधन शब्दस्य अर्थः इति अर्थः, अर्थात भावार्थकः। यस्मिन् अर्थे तस्य शब्दस्य साधुत्वं स अर्थः साधन पदेन उच्यते। अतएव करण साधनः, अधिकरण साधनः इत्यादयः प्रयोगाः तत्र तत्र संगच्छन्ते। एवञ्च प्रकृते अर्थ शब्दः अत्र कर्म साधनः, अर्थात कर्मणि यत्र प्रत्ययः। एकं सूत्रम् अत्यन्तमेव प्रसिद्धम् अकर्तरि च कारके संज्ञायाम्। प्रकृते कर्तृभिन्ने कारके घञ् प्रत्ययः भवति। अतः प्रकृते अर्थधातोः कर्मणि अत्र घञ् प्रत्ययः। अर्थः अर्थात बोध कर्म, यतो हि धात्वर्थः ज्ञानम् प्रत्यार्थः कर्म। एकः विषयः यदा यदा परिष्कारः अस्माभिः पठ्यते पाठ्यते वा भवद्भिरपि पठ्यते पाठ्यते, गुरुभिः स विषयः पुनः पुनः प्रोच्यते, तत्र सविषयार्थकानां धातूनां योगे कर्म प्रत्यार्थः विषयः विषयत्वं वा। नैयायिकानां मते विषयत्वम् अर्थः, अस्मन् मते तत्र विषयः इत्यर्थः, तत्र धर्मी अर्थः, क्वचित् क्वचित् विषयित्वम् अर्थः कर्म प्रत्यार्थस्य इति व्युत्पत्तिवादे द्वितीयाकारक प्रकरणे निरूपणमस्ति। किन्तु प्रकृते एतावन् मात्रं विवक्षितम्। अत्र अर्थः इत्यत्र घञ् प्रत्ययः कर्मणि, अत्र कर्म तावत् विषयरूपम्। एवञ्च प्रकृत्यर्थः ज्ञानम्, अर्थधात्वर्थः ज्ञानं बोधः, अप्रत्ययस्य घञ् प्रत्ययस्य कर्म अर्थः, कर्म नाम तावद् विषयः। आहत्य किं भवति, प्रकृति प्रत्ययाभ्यां बोध विषयः ज्ञान विषयः इत्यर्थः प्रतिपाद्यते। एवञ्च अर्थः बोध विषयः। पुनः प्रातिपदिकस्य इत्यत्र षष्ठी, षष्ठ्याः कः अर्थः, तदा अत्र उच्यते जन्यत्वमर्थः, जन्यता अर्थः। एवञ्च पश्यतु, अत्र चत्वारः शब्दाः, चत्वारि पदानि न्यायदिशा। पदार्थ विवेचन काले वयमपि नैयायिकाः तैः यथा सक्तं पदमङ्गीकृत्य पदार्थ विवेचनं शाब्दबोध प्रक्रियायाः विवेचनं क्रियते, तद्वदेव अस्माभिरपि क्रियते, तत्र चिन्ता नास्ति। किन्तु स्वमतं न जहति वैयाकरणाः, तैस्तावत् विषयत्वम् अर्थः क्रियते, अस्माभिः विषय अर्थः क्रियते। यत्र जन्यत्वम् उच्यते तस्य जन्य जनक भावः इत्यर्थः, किन्तु प्रतिपादन दिशा जन्यता जन्यत्वम् इत्यर्थः। एवञ्च अत्र चत्वारि कानि कानि पदानि भवन्ति। इदानीं प्रातिपदिक इति एकं प्रकृतिभूतं पदम्, अनन्तरं ङस् इति प्रत्ययरूपं पदम्, अनन्तरम् अर्थ थान्तः धातुपदं प्रकृतिपदम्, अनन्तरम् अप्रत्ययः पदम्। एवञ्च अत्र चत्वारि पदानि प्रकृते जातानि। प्रातिपदिकस्य अर्थः प्रकृत्यर्थस्य अर्थः भवद्भिः ज्ञायते एव, रामादि प्रातिपदिकम्। षष्ठ्यर्थः ङस् प्रत्यार्थः तावत् जन्यता। पुनः धात्वर्थः बोधः, प्रत्यार्थः विषयः। इदानीं शाब्दबोधः। शाब्दबोधः नाम पदार्थानां परस्परं योजनम्,
तत्र पदार्थानां यः सम्बन्धः तज्ज्ञानमेव शाब्दबोधः। शाब्दबोधः कश्चन अतिरिक्तः पदार्थः नास्ति। अतः इदानीं पदार्थानां योजनं कथं भवति क्रमेण, तदा प्रातिपदिकस्य निरूपितत्वसम्बन्धेन षष्ठ्यर्थे जन्यतायाम् अन्वयः, जन्यतायाः स्वरूपसम्बन्धेन जन्ये बोधे धात्वर्थे अन्वयः भवति। अनन्तरं विषयः तु अग्रे अस्त्येव, तस्य कथम् अन्वयः प्रायेण टीकाकाराः किं कुर्वन्ति, यत्र आवश्यकता भवति तत्र वदन्ति, अन्यान् विषयान् परित्यजन्ति। किन्तु अस्माभिः छात्राणां कृते अवश्यं वक्तव्यम्, अन्यथा यदा कदा कुत्र काठिन्यं क्लेशः भवति, शाब्दबोध प्रक्रियायां कालस्य कुत्र अन्वयः, वैयाकरण दिशा कथम अन्वयः, कर्मणि नैयायिक दिशा कथम शाब्दबोधः, तत्र केवलं चैत्रः पचति इति एकं वाक्यमादाय सर्वत्र शाब्दबोधः प्रतिपाद्यते। चैत्रेण तण्डुलः पच्यते इति वाक्यमादाय शाब्दबोधः उच्यते। किन्तु वाक्यानि अनन्तानि सन्ति। अनन्तेषु वाक्येषु कथं शाब्दबोधः अस्माभिः करणीयः, या रीतिः समीचीना सा रीतिः छात्रेभ्यः अस्माभिः सर्वैर्देया। तत्रापि वैयाकरणानां मते शाब्दबोधः सुकरः, नैयायिकानां मतेपि शाब्दबोधः सुकरः, यतः नैयायिकैः वैयाकरणैः महान् प्रयासः कृतः। किञ्चित् सारल्यमपि तत्र अनुभूयते, किन्तु मीमांसकृत्या एकस्मिन् ग्रन्थे एकत्र क्रमेण तादृशः बोधः भवेत् इति अन्वेषणम् अस्माभिरपि, यद्यपि तत्र बहुभिः विद्वद्भिः तत्र मीमांसा दिशा शाब्दबोधः क्रियते, अस्माभिरपि क्रियते, किन्तु तत्र नैयायिकापेक्षया वैयाकरणापेक्षया किञ्चित् काठिन्यं, किञ्च अहम् इदमपि इदानीं वदामि, तादृशस्य ग्रन्थस्य अभावोऽपि तत्र अवलोक्यते। यथा व्याकरण संप्रदाये तत्र प्रमाण निरूपकाः नैके ग्रन्थाः सन्ति, किन्तु तेषु ग्रन्थेषु क्रमिकत्वम् अस्माभिः तथा नानुभूयते। यथा मीमांसा शास्त्रे तत्र प्रमाणानां निरूपणं, वेदान्ते प्रमाणानां निरूपणं, नैयायिकस्य आरंभिक ग्रन्थे तर्कसंग्रहे तत्र वाक्यपदीये, तत्र मंजूषायां यद्यपि इमे विषयाः सन्ति, किन्तु बालः कश्चन झटिति पठितुं नार्हति इति अहं किञ्चित् अनुभवामि। भवेन्नाम अन्ये ग्रन्थाः स्युः ये अस्माकं दृष्टिपथे नैव आगताः स्युः, किन्तु किञ्चित् काठिन्यम् अस्माभिः अनुभूयते। यथा शाब्दबोधे वैयाकरणमते सारल्यम् अनुभूयते, नैयायिक मते यथा सारल्यम् अनुभूयते, मीमांसक मतेपि तादृशः कश्चन शाब्दबोधम् अधिकृत्य अस्माभिः ग्रन्थः अवश्यं रचनीयः। अस्तु, इदानीं धात्वर्थस्य बोधस्य निरूपितत्वसम्बन्धेन प्रत्यार्थैकदेश विषयतायाम् अन्वयः। आहत्य अत्र शाब्दबोधः भवति प्रातिपदिक निरूपित जन्यता विशिष्ट बोध निरूपित विषयतावान अर्थः प्रातिपदिकार्थः। सरल भाषायाम् एवं वक्तुं शक्यते, प्रातिपदिक जन्यः यः बोधः, तादृशस्य बोधस्य यः यः विषयः भवति, सः सः अर्थः प्रातिपदिकार्थः भवति। अर्थात् अतएव तत्र एवं वर्णनमपि कृतं वर्तते, प्रातिपदिकजन्य बोध विषयः अर्थः प्रातिपदिकार्थः। एकम् उदाहरणम् अहं वदामि। यथा रामः इति उच्यते, राम इति प्रातिपदिक श्रवणानन्तरम् अस्माकं कश्चन बोधः जायते। बोधः सविषयकः भवति, तत्र अवश्यं कश्चन विषयः। कः कः विषयः? घटः इति उच्यमाने घटः किञ्चित् द्रव्यमस्ति, घटत्वं कश्चन धर्मः वर्तते, पुंस्तोऽपि अस्ति, एकत्वमस्ति, लिङ्गं किञ्चिदस्ति, कारकमपि किञ्चिदस्ति। एवं पञ्च अर्थाः सर्वत्रैव प्रातिपदिकात् प्रतीयन्ते। सर्वत्र इत्यस्य अभिप्रायः वर्तते अव्ययशब्दान् परित्यज्य।
सर्वत्रैव लिंगम प्रतीयते संख्या प्रतीयते इति न, अपितु यत्र प्रतीति योग्यता वर्तते घटपटादिषु पंच अर्थाः अवश्यं प्रतीयन्ते, एतावता इयं प्रसिद्धिः पंचकं प्रातिपदिकार्थः। एवञ्च प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः इति षष्ठी तत्पुरुषः। प्रातिपदिकस्य इत्यत्र षष्ठ्यर्थः जन्यत्वम्, अर्थः इति शब्दः यौगिकः इति तस्य अभिप्रायः टीकाकर्तुः। अत्र अर्थधातुः यद्यपि याचनार्थकत्वेन प्रसिद्धः अथापि अत्र ज्ञानार्थकः अंगीक्रियते धातूनाम् अनेकार्थत्वात् इति नियमम् आदाय। घय प्रत्ययः कर्मणि, कर्मणि विहितस्य घय प्रत्ययस्य अत्र विषयः अर्थः विषयतावान् वा अर्थः वैयाकरणरीत्या तत्र प्रातिपदिकस्य निरूपितत्व संबंधेन षष्ठ्यर्थ जन्यतायाम् अन्वयः, जन्यतायाः स्वरूप संबंधेन बोधे अन्वयः, धात्वर्थस्य बोधस्य निरूपितत्व संबंधेन विषयतायाम् अन्वयः, एवञ्च आहत्य शाब्दबोधः भवति प्रातिपदिकार्थ शब्दात् प्रातिपदिक जन्य बोध विषय अर्थः प्रातिपदिकार्थः। इयं रीतिः टीकाकर्तुः सभापति शर्मोपाध्यायस्य वर्तते। अन्यासु टीकासु अस्य शब्दस्य ईदृशं व्याख्यानं नावलोक्यते, यतोहि अन्ये टीकाकाराः ये केचनपि सन्ति कौमुद्याः, प्रायेण उत्तरभारते प्रसिद्धाः टीकाः सन्ति, तासु टीकासु प्रक्रियाया बाहुल्यं दत्तं, यतोहि अल्पे वयसि छात्राः तावन्तं विषयं पठितुं योग्याः न भवन्ति इति कृत्वा, किन्तु अस्माकं सर्वेषां महान् उपकारः लक्ष्मी टीकाकृता एका नूतना दृष्टिः अस्माकं पुरतः दत्ता वर्तते। किन्तु मन्येऽहं यथा नैयायिकाः वदन्ति तद्वदत्र व्याख्यानं कर्तुं शक्यते। यः अर्थशब्दस्य प्रसिद्धः अर्थः अभिधेयः, अभिधेयः अभिधा विषयः। अभिधा इति शब्दः साहित्यशास्त्रे अत्यन्तं प्रसिद्धः। अभिधा शक्तिर्भेदः, मनमते वृत्तिर्भेदः शक्तिः, शक्तिपर्यायभूता अभिधा वर्तते। एवञ्च अर्थः अभिधेयः अभिधा विषयः। पुनः प्रातिपदिकस्य इत्यत्र षष्ठी वर्तते। इदानीं यदि अर्थशब्दस्य अभिधेयः अर्थः तदात्र जन्यत्वं मास्तु। अत्र प्रातिपदिकस्य इत्यत्र षष्ठ्यर्थः वृत्तित्वम्। एवञ्च वृत्तित्वमुच्यतां, निष्ठत्वमुच्यताम्, आधेयत्वं वा उच्यतां। तदा अर्थः भवति प्रातिपदिक निष्ठाया अभिधा, प्रातिपदिक निष्ठाया शक्तिः, तस्याः शक्तेः विषयः अर्थः प्रातिपदिकार्थः। छात्राणां कृते ये प्रौढाः छात्राः सन्ति तेषां कृते योजनं कथम् अस्ति इदं पश्यन्तु। किं भवति, शब्दे काचित् शक्तिर्भवति, यद्यपि सा शक्तिः शब्देपि तिष्ठति अर्थेपि तिष्ठति। संबंध रूपा सा शक्तिः, संबंधस्य उभयनिष्ठत्वात् शब्देव सा शक्तिः अर्थे नास्ति इति वक्तुं न शक्यते। किन्तु व्यवहारः अयमेव वर्तते, घटार्थ निरूपिता शक्ति कुत्र, तदा उच्यते घट शब्दे। पटार्थ निरूपिता शक्ति कुत्र, तदा पट शब्दे। अतः एवं प्रसिद्धि वर्तते शक्तिस्तावत् शब्दे तिष्ठति। तर्हि शब्दः आधारः, शक्तिस्तावत् आधेयभूता। अतः अत्र प्रातिपदिक निष्ठा शक्ति, प्रातिपदिक निष्ठा अभिधा। अभिधायाः विषयः कः भवति, अर्थः एव भवति। यस्य अर्थस्य तया शक्त्या बोधः जायते स एव अर्थः तस्याः शक्तेः विषयः। एवञ्च प्रकृते किमस्ति, प्रातिपदिकस्य अर्थः, प्रातिपदिक ङस् अर्थ।
तत्र प्रातिपदिक शब्दस्य अर्थः प्रसिद्धः। षष्ठ्यर्थः वृत्तित्वम्। अत्र वृत्तिता कुत्र वर्तते? अभिधायाम्। तत्र किं निरूपिता वृत्तिता? प्रातिपदिक निरूपिता वृत्तिता। एतावता प्रातिपदिकस्य निरूपितत्व संबंधेन वृत्तितायाम् अन्वयः, आधेयतायाम् अन्वयः। आधेयः कः? आधेया वर्तते अभिधा, अतः आधेयता अभिधायां वर्तते। तत्र आधेयता वृत्तिता स्वरूप संबंधेन अभिधायां सक्तौ वृत्तौ वा उच्यता। पुनः अभिधा तावत् विषयत्व संबंधेन अर्थे गच्छति। एवंच आहत्य अर्थः भवति प्रातिपदिक निष्ठायासक्ति तद विषयः प्रातिपदिकार्थ शब्दस्य इदानीम् अर्थः। अतएव सर्वत्र परंपरायां भवद्भिः श्रुतं स्यात् प्रातिपदिक निष्ठ शक्ति विषयी भूतो अर्थः प्रातिपदिकार्थः इति। इयं व्युत्पत्तिः अत्यन्तं प्राचीना। तत्र परंपरायां यथा पूर्वं सर्वैः व्याख्याकृतभिः इयं व्युत्पत्तिः कृता वर्तते, तां व्युत्पत्तिमपि यदि स्वीकुर्मः काचित् क्षतिर्नास्ति। अतः उच्यते अपि अस्माभिः प्रातिपदिक निष्ठा या शक्तिः तस्याः शक्तेः विषयाः के अर्थाः तदा एका कारिकापि सर्वैरुच्यते। स्वार्थो द्रव्यञ्च लिङ्गञ्च संख्याकारकमेव च अमी पंचैव नामार्थाः त्रयः केषाञ्चिदग्रिमाः। इयं कारिका नैव अपूर्वा, अपितु लोके प्रातिपदिकस्य एषु पंचसु अर्थेषु शक्तिः अस्माभिः अनुभूता वर्तते। यतः शक्तेर्निर्णयः यथा अन्वय व्यतिरेकः इति उच्यते, यथा घटः इति उच्यते, पटवः उच्यते। तर्हि घट इति पदं, घट इति प्रातिपदिकं यदा अस्माभिः श्रूयते, अन्येन केनापि श्रूयते, तदा तस्य श्रोतुः कश्चन बोधः उत्पद्यते। कस्य बोधः? घटः इति द्रव्यं, तत्र घटत्वं कश्चन धर्मः। पुनः घटः इति उच्यमाने पुंस्त्वं लिङ्गमपि प्रतीयते, एकत्वं प्रतीयते। घटः इति केवलं न भवति, अवश्यम् अस्ति, भवति, काचित् क्रिया भवति, कर्तृत्वमपि प्रतीयते। एवंच पंच अर्थाः अवश्यं प्रातिपदिकात् प्रतीयन्ते। एतावता पंचकं प्रातिपदिकार्थः इति प्रसिद्धिः वर्तते। एवंच अत्र अन्ते इदमेव कथनं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः, अर्थात प्रातिपदिक का जो अर्थ है वो प्रातिपदिकार्थ है। प्रातिपदिकार्थ शब्द से व्युत्पत्ति ही लक्ष्मी टीका कृता नूतन रीत्या कृता वर्तते। तन्मते इयान भेदः अर्थ शब्दः यौगिकः इति भाति, रूढ़िर्नास्ति तन्मते। किंतु यथा प्रसिद्धि वर्तते अर्थः अभिधेयः, अर्थ शब्दस्य अभिधेय अर्थे रूढ़िं मत्वापि तत्र तत्र विग्रहः व्युत्पत्तिः कृता वर्तते। अर्थे कश्चन भेदः नास्ति। प्रातिपदिकस्य अर्थः इत्यत्र तन्मते प्रातिपदिक जन्य बोध विषयः अर्थः, अथापि तयेव अर्थाः गृह्यन्ते। प्रातिपदिकस्य अर्थः प्रातिपदिकस्य अभिधेयः इति विग्रहं मत्वा यदि व्युत्पत्तिः क्रियते, अथापि तयेव अर्थाः गृह्यन्ते। किन्तु प्रकारद्वयेन अस्य विग्रहः तत्र तत्र अस्माभिः अवाप्यते। मया तु अन्यानि अपि व्याख्यानानि स्वीय प्रबन्धे प्रस्तुतानि सन्ति। तत्तु केवलं मनोविनोदाय, वस्तुतः टीकाकृता यदुक्तं परंपरायां यदवाप्यते तद विग्रहवाक्यम् अस्माभिः ग्राह्यं, तेनैव प्रकारेण अस्माभिः विग्रह कार्यः। अस्तु, इदानीं प्रातिपदिकस्य अर्थः प्रातिपदिकार्थः एतावत् पर्यन्तं षष्ठी तत्पुरुषः। अनन्तरं
प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्च इति प्रातिपदिकार्थ लिंग परिमाण वचनानि अयं समासः इतरेतर योग द्वन्द्वः इति भवद्भिः सर्वैः ज्ञायते। अत्र कथनस्य आवश्यकता नास्ति। किन्तु अत्र केचन छात्राः वदन्ति भो सर्वत्रैव व्याख्यानं विग्रहवाक्यं तत्र बहुवचनेन दत्तम्। एवमपि वक्तुं शक्यते प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्च इत्येतेषां समाहारः। अतः प्रातिपदिकार्थ लिंग परिमाण वचनम् इति कथन न भवति। तदा क्लेशः नास्ति, अत्र कोलाहलस्य आवश्यकता नास्ति। क्वापि यद्यपि यावत्यः टीकाः अस्माभिः इदानीं पर्यन्तम् अवलोकिताः तत्र द्वन्द्वः द्वन्द्वः इति लिख्यते, समाहारः कथं नास्ति, इतरेतर योग द्वन्द्वः कथं नास्ति इति तु विवादः क्वापि नास्ति, न दृश्यते। अतः यदि उच्यते अत्र कथं नास्ति तदा अस्य अत्र अवसरः एव न प्रतिभाति मम बुद्धौ। अतः यदि कश्चन समाहार द्वन्द्वमपि करोति क्रियतां को वा विद्वेषः। किन्तु अत्र सर्वत्र तथैव परम्परायाम् अस्माभिः विग्रहवाक्यं दृश्यते प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्च इति प्रातिपदिकार्थ लिंग परिमाण वचनानि एतावत् पर्यन्तं द्वन्द्वः। अनन्तरं प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति विग्रहवाक्यं समासस्वरूपं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम्। अयं समासः कः समासः? सर्वत्र लिख्यते मयूरव्यंजकादित्वात् समासः, किन्तु समासस्य नाम किं? तदा उच्यतां तत्पुरुषः। यतः मयूरव्यंजकादयश्चेति सूत्रं तत्पुरुषस्य अधिकारे पठितं वर्तते, एतावता अयं समासः तत्पुरुष समासः भवद्भिः वक्तव्यः। एवञ्च पुनरेकवारं स्मारयामि, पदं पदं प्रतीति प्रतिपदम् अव्ययीभावः, प्रतिपदम् अर्हति इति प्रातिपदिकं, तदर्हति इति सूत्रेण ठय प्रत्ययः, प्रातिपदिकार्थस्य लिंगञ्च परिमाणञ्च वचनञ्च इति प्रातिपदिकार्थ लिंग परिमाण वचनानि इति इतरेतर योग द्वन्द्वः। अनन्तरं प्रातिपदिकार्थ लिंग परिमाण वचनानि एव इति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रम् इति तत्पुरुषः। तस्मिन् प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे एवं सप्तम्यन्तं समस्तं पदं ज्ञातुं शक्यते। अनन्तरम् अत्र बहवः विषयाः सन्ति। पुनः यदि इदानीं नूतनः विषयः उच्यते भवितुं नार्हति। पुनः अत्र मात्र शब्द विषये समास विषये अवश्यं किञ्चित् वक्तव्यमस्ति। स विषयः अस्माभिः तत्र स्वः उच्यते। महान्तोषः अन्ते इदमेव अहं वदामि यत् पुनरेकवारं पाठयितुम् अहम् अत्र फेस्बुक माध्यमेन प्रवृत्तः। अनेन सर्वत्र पठितुं शक्यते, पाठयितुं शक्यते। इदानीम् अहं काश्यां नास्मि, अथापि पाठयितुम् इदानीम् अहं प्रवृत्तः। महान्तोषः क्वापि स्थित्वा अनेन माध्यमेन अस्माभिः पाठयितुं शक्यते। भवद्भिः सर्वैः अस्माकं कृते अयम् अवसरः दत्तः। भवतां समेषां कृते धन्यवादः।